महागणाधिपतये नमः। ओम लक्ष्मी नारायणाभ्यां नमः। ओम उमा महेश्वराभ्यां नमः। ओम सची पुनराभ्यां नमः। ओम इष्टदेवताभ्यो नमः। ओम कुलदेवताभ्यो नमः। ओम ग्राम देवताभ्यो नमः। ओम स्थान देवताभ्यो नमः। ओम वासुदेवताभ्यो नमः। ओम सर्वेभ्यो देवेभ्यो नमः। ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम सिद्धि बुद्धि सहिताय श्रीमन महागणाधिपतये नमः। अधः नमस्कृत। ओम सुमुख सचेक दन्तश्च कपिलो गजकर्णकः लंबोदरश्च विघ्नो विघ्ननाशो विनायकः दुर्मकेतो गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेक्षो यादपि पूजारम्भे विवाहे च परवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्ते न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नावदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभिभासिद्धर्थं पूजितो या सुरासुरेः सर्वविघ्नहरे तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरे नारायणि नमस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनो हरिः। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते दूरं सम्भ्रामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय। श्यामोर्दयस्थो जनार्दनः यत्र योगेश्वरः कृष्ण यत्र पार्थो मनोर्धरः तत्र श्रीब्रजो भूतानि ध्रुवाणि त्रिमतिं ममाम् अनन्या चिन्तयन्तो मां येनया परिपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं। स्मृति सकल कल्याणं भाजनं यत्र जायते पुरुषं तं यं नित्यं भजरामि शरणं हरिं। सर्वे सारम्भकारेषु श्रेयस्ति भुवनेश्वरः देवादिसन्तो न सिद्धे ब्रह्मेशा न जनार्दनः विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशी गुहा गंगा भवानी मणिकर्णिकां वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुर्भानु ब्रह्मा विष्णु महेश्वरः सरस्वतीं प्रणम्यादौ सर्वकार्यात् सिद्धयेत्। ओम श्रीमन् महागणाधिपतये नमः। हरिः ओम नमस्कृत्य पुण्यप्राप्ता श्री परमात्मने नमः। शङ्कर अभी करने वाली क्या करोगे? हरि ओम विष्णु बोलेंगे सभी जितने यहाँ बैठे हुए हैं सभी ये संकल्प बोलेंगे, हे परमपिता परमेश्वर ओम विष्णु ओम विष्णु ओम विष्णु श्री परमात्मे पुराणे पुरुषोत्तमाय द्वितीयाः हरे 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 श्वेतः बाराः कल्पे ओम अष्टं विशतमे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भरतखंडे आर्या भरतंगते इंद्रप्रस्थ क्षेत्रे यमुना नद्या तीरे दिल्ली प्रदेशः अंतर्गते निहाल विहार ग्रामस्य यत्र स्थाने डीडीए पार्क स्थाने संवत 2080 साके संवत 1945 महामंगलवासे कार्तिक मासे शुभे शुक्ल पक्षे चतुर्थ्यां तिथो नाम शुक्ल पक्षे पूर्वाषाढ़ नक्षत्रे धृति योगे वृष्टिकरणे भवतकरणे शुक्रवार वासरे अहं सर्वे बन्धुबान्धवाः अहं सर्वे बन्धुबान्धवाः इष्टमहिष्ट सहितं छठी पूजन निमित्ते यत्र स्थान भूमि पूजन करिष्यामि। भूमि पूजनेन सकल कार्य सिद्धार्थे ओम मनसः कर्मणः वाचः सकल दोष निवृत्तानि आयुः बुद्धि सुख समृद्धि सर्वकामना सिद्धार्थाय एतानि पूजनं करिष्ये। ओम परमात्मा। परमात्मने नमः। ओम जाग्रतो धूरिमुदयति मनसतसं ज्योतिकं ज्योतिरेकं तन्मे मनः शिवे मस्तो संकुणासि सिद्धिरस्तो शुभं भवतो सुवानि सम्भवन्तु। हरिः ओम्। ॐ गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वसो महं जानिहि गर्भदान त्वा सुजातु गर्भदाः श्रीमन्महागणाधिपतये नमः। आगच्छ देवासयताचित्रो भवः चतुर्जं कृष्यामि तावत् भव। ओम गणपति मंगलमूर्ति गणेश सम्मिका बाह्याभ्यं अष्टाभ्यां पूज्यां गणेश सम्मिकाभ्यो नमः। हरिः ओम्।